मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नार। प्रधानमंत्री नरेंद्र मोदी स्वकीयायां द्विदिवसीयायां यात्रायाम् उत्तर प्रदेशस्य वाराणसी नगरं प्राप्तवान्। तत्र सः महिला सम्मेलनम् इति कार्यक्रमे भागं भजितवान्। सहैव 50,300 कोटि रूप्यकाणां विविध परियोजनानाम् उद्घाटनं शिलान्यासं च कृतवान्। प्रधानमंत्री श्वः सायं अमृत भारत एक्सप्रेस इति रेलयानद्वयस्य ध्वजोत्तोलनेन सह शुभारम्भं कृतवान्। एतयोः रेलयानयोः एकं रेलयानं बनारस नगरात् पुणे जनपदस्य हदप्सर रेलस्थानकं यावत् अपरं च अयोध्यातः समारभ्य मुम्बई नगरस्य लोकमान्य तिलक टर्मिनस् स्थानकं प्रति गमिष्यतः। प्रधानमंत्री नरेंद्र मोदी गंगटोक नगरस्य पाल्जोर क्रीडाङ्गणे 400 कोटि रूप्यकाणां बहुविध विकास परियोजनानाम् उद्घाटनं शिलान्यासं च कृतवान्। सः पूर्वोत्तर क्षेत्राणां कृते 6 क्रिकेट अकादमीनां घोषणाम् अपि अकरोत्। सिक्किम राज्यस्य 50तमस्य राज्योत्सव समापन समारोहे सः परियोजनानाम् उद्घाटनम् अकरोत्। जनसमूहं सम्बोधयन् श्री मोदी पूर्वोत्तरं भारतस्य अष्टलक्ष्मी इति वर्णितवान्। तथा च एक्ट ईस्ट एक्ट फास्ट इत्यस्य प्रशासकीय संकल्पस्य उपरि अवधानं प्रदत्तवान्। प्रधानमन्त्रिणा सिक्किम राज्यं पूर्वस्य स्वर्गमिति वर्णितं। राज्यस्य बृहत्तमासु पर्यटनक्षमतासु बलं प्रदत्तम्। सः अवदत् यत् सिक्किम राज्ये मूलसौकर्याणां सम्पर्काणां च उन्नत्यै सर्वकारः सर्वोच्च प्राथमिकतां प्रददाति। प्रधानमन्त्री अवदत् यत् जैविक प्राकृतिक कृषिक्षेत्रे सिक्किम राज्यस्य साफल्यं देशस्य कृते आदर्शः अभवत्। अस्य अवसरस्य स्मरणार्थम् एकतायाः सहस्राणि सोपानानि इत्यनेन शीर्षकेण भव्यः सांस्कृतिक कार्यक्रमः आयोजितः, यस्मिन् सार्ध 1,000तोऽप्यधिकाः स्थानीय कलाकाराः सम्मिलिताः अभवन्। वर्धमानस्य तापस्य उष्णतरङ्गस्य च प्रतिकूल प्रभावात् कर्मकराणां श्रमिकाणां च रक्षणाय सर्वकारेण राज्यानां केन्द्रशासित प्रदेशानां च कृते राष्ट्रव्यापी उष्णतरंग परामर्शः प्रसारितः अस्ति। रक्षामंत्री राजनाथ सिंहः आतंकवादं विरुध्य कठोर संचेतनानाम् अयच्छत्। आतंकवादस्य केन्द्राणि न्यायोचित दण्डात् मुक्तानि न सन्ति इति सुदृढीकृतवान्। पश्चिम बंगाल राज्ये अद्य विधानसभा निर्वाचनस्य द्वितीयान्तिमचरणाय मतदानस्य कृते सर्वाः सज्जताः पूरिताः सन्ति। अस्मिन् चरणे 7 मण्डलानाम् आहत्य 240 निर्वाचनक्षेत्रेषु मतदानं भविष्यति। आहत्य 48,400 प्रत्याशिनः नैर्वाचनिक समाराङ्गणे सन्ति। तेषु 20,200 यावत् महिलाः सन्ति। अस्मिन् चरणे 20,00,000 मतदातारः सन्ति, यस्मिन् 1,00,000 महिलाः 92,700 यावत् किन्नरः मतदातारः च सन्ति। आरक्षकैः सुरक्षा अभियानानि तीव्रीकृतानि सन्ति। केन्द्रीय रेल सूचना प्रसारण मंत्री अश्विनी वैष्णवः आंध्र प्रदेशस्य मुख्यमंत्री एन चंद्रबाबू नायडू इत्यनेन सह सम्मिल्य विशाखापट्टनम में गूगल क्लाउड इंडिया AI हब इत्यस्य शिलान्यासं कृतवान्। कार्यक्रमत्रयाय उपस्थितं जनसमूहं सम्बोधयन् केन्द्रीय मंत्री अवदत् यत् इलेक्ट्रॉनिक्स उत्पादनं, सेमीकंडक्टर उत्पादनं, उन्नत चिप विन्यासं, कृत्रिम बुद्धि प्रौद्योगिकीं च प्रति अग्रे गमिष्यति। मन्त्रीवर्यः अवदत् यत् प्रधानमन्त्रिणः नरेन्द्र मोदी वर्यस्य मेक इन इंडिया इति दृष्टिकोणम् अनुसरत्
विश्वव्यापी विश्वसनीयः च इलेक्ट्रॉनिक्स निर्माण सहभागी इति रूपेण भारतं द्रुतगत्या उद्भूतम् अस्ति। दाऊद इब्राहिम इति कुख्यातस्य मादकद्रव्याणां निकटसहायकः व्यापारी च मोहम्मद सलीम डोला इत्येषः ह्यः प्रातःकाले भारतं प्रति आनीतः। केन्द्रीय गृहमन्त्री अमित शाह अवदत् यत् नार्कोटिक्स् कंट्रोल ब्यूरो इत्यनेन तुर्कीदेशात् सलीम डोला इत्यस्य प्रत्यावर्तन प्रक्रियायां महती सफलता प्राप्ता। एकस्मिन् सामाजिक सञ्जाल सन्देशे श्री शाहवर्यः अवदत् यत् सलीम डोला इत्यस्य निगडनेन संगठित अपराध संघस्य सदस्याः न्यायालयम् आनेतुं नरेन्द्र मोदी सर्वकारस्य दृढः संकल्पः प्रतिबिम्बयते। शिक्षा मंत्री धर्मेन्द्र प्रधानः वर्तमान सत्राय एनसीईआरटी इत्यनेन सद्य एव प्रकाशितानां पाठ्यपुस्तकानाम् उपलब्धतायाः वितरणस्य च समीक्षाम् अकरोत्। शिक्षा मन्त्रालयेन प्रोक्तं यत् मन्त्रिवर्येण राज्य प्रशासनैः वितरकैः च राज्येषु केन्द्रशासितप्रदेशेषु विशेषरूपेण ग्रामीणक्षेत्रेषु च पाठ्यपुस्तकानाम् उपलब्धतां वितरणसम्बद्धं च विषयम् अवलम्ब्य चर्चा कृता। श्री प्रधानेन सम्बद्धाधारिणः पुस्तकानां सुगम वितरणाय उपलब्धतायै च निर्दिष्टाः। सहैव ई-पाठशाला चेत्यादिषु अन्तर्जालपटलेषु पुस्तकानां डिजिटल छायाप्रतीनाम् उपलब्धता अपि भवेदिति निर्दिष्टा। इति वार्ताः। धन्यवादाः।